समुन्मीलत् संवित् कमलमकरन्दैकरसिकम् भजेऽहं सद्वन्द्वम् किमपि महतां मानसचरम् यदा लापात् अष्टादश गुणित विद्या परिणतिः यदा दत्ते दोषात् गुणमखिलमद्भ्यः पयैव। श्री गुरुभ्यो नमः। वंदे संस्कृत मातरम। सर्वेभ्यः शुभ सायं नमस्कारः। एतावत् पर्यन्तं मालविकायाः तथा परिव्राजिकायाः पूर्ववृत्तान्तः ज्ञातः। इदानीं मालविका विदर्भराजपुत्री इति, अनन्तरं परिव्राजिका इदानीं या यतिवेशधारिणी आर्यसुमतेः अनुजा इति। एतावत् पर्यन्तं तत्सर्वं ज्ञातं। महाराजः अपि एतयोः परिव्राजिका द्वारा एतत् सर्वं शृणोति। अनन्तरं सा वदति किमर्थं सा एवं किमर्थं तया यतिवेशस्य धारणम् अत्यावश्यकम् अभवत् इति। तत् श्रुत्वा महाराजः अपि युक्तः सज्जनस्य एष पन्थाः। अनन्तरं किं जातम् इति पृच्छति। परिव्राजिका वदति, ततः इयमपि आटविकेभ्यः वीरसेना देवीं गता देवी गृहे लब्धप्रवेशया मया पुनर्दृष्टा इत्येतद् अवसानं कथायाः। एवम् उक्त्वा कथां स्थगयति। इत्युक्ते वनचरेभ्यः मालविका कुत्रचित् कस्मिंश्चित् प्रदेशे दृष्टा। ते तां नीत्वा वीरसेनाय समर्पितवन्तः। वीरसेनः पुनः धारिणी देवीं प्रति ताम् आनीतवान्, अनन्तरं तस्यै समर्पितवान्। इदानीं देवी गृहे इत्युक्ते धारिण्याः अन्तःपुरे लब्धप्रवेशया या लब्धप्रवेश मालविका ताम् अहं पुनः दृष्टवती इति परिव्राजिका वदति। इत्येतदवसानं कथायाः। एवम् उक्त्वा विरमति। मालविकायाः इदानीं तस्याः मनसि एकस्मिन् पार्श्वे सन्तोषः अस्ति। मम अहं सामान्य युवती न राजकुमारी इति ज्ञातं सर्वैः इति। अनन्तरम् इदानीं महाराजः किं तस्य निर्धारः कः भवेत् इति तस्याः मनसि आत्मगतं सा वदति। किं नु खलु साम्प्रतं भर्ता भणति। इदानीं भर्ता इत्युक्ते महाराजः साम्प्रतम् इदानीं भर्ता किं भणति। सः भणति इत्युक्ते तस्य अग्रिम कार्यं किं वा भवेत्। अहो तावत् पर्यन्तमेव एतद् महाराजस्य वाक्यम्। इत्युक्ते सः मम विषये किं चिन्तयति, धारिण्याः कीदृशं चिन्तनं भवेत्, एवं सर्वेषां मनसि मम विषये तेषां विचारः कः इति सा चिन्तयति। राजा एतत् सर्वं श्रुत्वा अहो परिभवोपहारिणो विनिपाताः। परिभव इत्युक्ते अपमानं,
उपहारिणः विनिपाताः इति आपदः विपदः आपदः परिभव उपहारिणः एते आपदः this calamity brings on humiliation परिभवः इत्युक्ते अपमाननम् अथवा humiliation उपहारिणः इत्युक्ते ते परिभवम् अपमानम् एव उपायनम् इति स्वीकृत्य आगच्छन्ति विपदः विपत्काले अतीव अपमानं भवति कुतः सः किमर्थम् एवम् इति वदति प्रेष्यभावेन नामेयं देवी शब्दक्षमा सति स्नानीय वस्त्रक्रियया स्नानीय वस्त्रक्रियया पत्रोर्णं वोपयुज्यते प्रेष्यभावेन नामेयं देवी शब्दक्षमा सति स्नानीय वस्त्रक्रियया पत्रोर्णं वोपयुज्यते प्रेष्यभावेन नाम इयं देवी शब्दक्षमा सति स्नानीय वस्त्रक्रियया पत्रोर्णं वा उपयुज्यते अनुष्टुप् छन्दः अन्वयं वदामि देवी शब्दक्षमा सति इयं प्रेष्यभावेन नाम स्नानीय वस्त्रक्रियया पत्रोर्णं वा उपयुज्यते पुनरेकवारं वदामि देवी शब्दक्षमा सति इयं प्रेष्यभावेन नाम स्नानीय वस्त्रक्रियया पत्रोर्णं वा उपयुज्यते आंग्लभाषया वदामि अनन्तरं पदानि पश्यामः This lady being worthy of the title queen Devi Shabdakshama this lady being worthy of the title queen has been used in the capacity of a servant like a silk garment used for the purpose of a bathing garment सुलभमेव अस्ति तत्र क्लेशः नास्ति देवी शब्दक्षमा देवी शब्दयोग्या देवी इति आह्वयितुं या योग्या अस्ति इत्युक्ते देवी इति राज्ञी नाम भवति तथा देवी शब्दक्षमा इत्युक्ते योग्या देवी शब्दक्षमा देवी इति शब्दयोग्या सती भूयमाना इयम् इत्युक्ते मालविका प्रेष्यभावेन नाम प्रेष्यभाव इत्युक्ते परिचारकत्वेन नियुज्यते नाम इत्युक्ते किल इति अर्थं ददाति या देवी इति शब्देन सर्वैः अत्यन्त आदरपूर्वकं देवी शब्देन एतस्याः संबोधनं भवितुं योग्या अस्ति एषा मालविका इदानीं प्रेष्यभावेन नाम इदानीं एषा परिचारकत्वेन नियुज्यते किल एतत् कथम् अस्ति इति सः वर्णयति स्नानीय वस्त्रक्रियया पत्रोर्णं वा उपयुज्यते पत्रोर्णम् इत्युक्ते द ग्लासी सिल्क गार्मेंट क्षौमम् अथवा दुकूलं क्षौमम् इति वक्तुं शक्यते पत्रोर्णं स्नानीय वस्त्रक्रियया वा उपयुज्यते यत् अतीव अमूल्यं वस्त्रम् अस्ति पत्रोर्णं तत् इदानीं स्नानीय वस्त्रक्रियया इत्युक्ते स्नानोपयुक्तम् अतीव सामान्यं वस्त्रम् इव मालविकायाः दासीत्वेन उपयोगः अत्र एतेन तुलना कृता उपमाम् उपयुज्य वदति यथा स्नानार्थं वयं सामान्यवस्त्रं कार्पासवस्त्रम् उपयोगं कुर्मः तथा यत् अतीव अमूल्यं वस्त्रम् आसीत् पत्रोर्णं तदिदानीं स्नानीय वस्त्रक्रियया यथा उपयुज्यते तथा देवी शब्दक्षमा सति इयं मालविका प्रेष्यभावेन नाम एतस्याः इत्युक्ते
मानव जीवने मनुष्य जीवने एवमेव सर्वदा सुखम् इति न भवति। कदाचित् एषा तु राजकुमारी बहु कष्टान् अनुभूतवती मध्ये। एतावत् पर्यन्तं it was a very smooth this thing, the previous till the previous अंका मालविका तथा अग्निमित्रयोः केवलं तयोः परस्पर दर्शनं वार्तालापः एवं। किन्तु इदानीं यदा मालविकायाः पूर्ववृत्तान्तः ज्ञायते तेन राजकुमारी भूत्वापि जीवने किं किं कष्टं सा अनुभूतवती इति। एतत् सामान्यतः कालिदासस्य प्रायः 3 नाटकेषु अपि एषः भावः दृश्यते। इत्युक्ते जीवने यः कोऽपि भवतु मनुष्यजीवने सुखं दुःखं चक्रारपङ्क्तिरिव गच्छति भाग्यपङ्क्तिः इति अत्र कुत्रचित् अस्ति सुभाषिते। सुखमपि भवति दुःखमपि भवति, दुःखस्य अनन्तरं सुखम् इतोपि अधिकसुखमिव भाति। तदपि सः अन्यत्र वदति कथं भवति, बहु दुःखम् अनुभूय सुखं कथं भवति इत्यपि कालिदासेन अन्य कुत्रचित् उक्तमस्ति। अत्र तया अनुभूतं कष्टं श्रुत्वा सर्वे ते अपि दुःखिताः भवन्ति। महाराजस्य मनसि अपि अस्माभिः अपि अपराधः कृतः। एषा तु राजकुमारी देवी शब्दयोग्या, एतस्याः ईदृशी दशा जाता खलु इति सः सन्तापं प्रकटयति। धारिण्याः तु इतोपि दुःखं भवति। भगवती त्वया विजनवतीं मालविकाम् अनाचक्षाणया असाम्प्रतं कृतम्। तस्याः मनसि बहु परिव्राजिकायाः विषये किञ्चित् असमाधानम् अस्ति। यतः सा तु जानाति स्म मालविकां सा अन्तःपुरे मया दृष्टा इति उक्तवती। अतः धारिणी चिन्तयति एतद् ज्ञात्वापि किमर्थम् एषा मां न बोधितवती। भगवती पूज्या त्वया अभिजनवतीं मालविकाम्, अभिजनवतीम् इत्युक्ते कुलीनाम्, नोबल बार्न्। त्वया अभिजनवतीं मालविकाम् अनाचक्षाणया, अनाचक्षाणया इत्युक्ते तस्याः विषये, आचक्षा इत्युक्ते कथनम् इति, तस्याः विषये यत्किमपि वदति चेत् तथा भवति। अनाचक्षाणया इत्युक्ते किमपि न उक्त्वा असाम्प्रतं कृतम् इत्युक्ते यत् भवत्या कृतं तद् अयुक्तम्। असाम्प्रतम् इत्युक्ते योग्यं न। तस्याः उन्नतवंश सम्भवकथां भवती न उक्तवती, अत एव मया एतत् सर्वम् आचरितम्। So you acted improperly by not telling that Malavika was of noble descent इति वदति। अत्र तस्याः आशयः कः? मालविका तु राजकुमारी अस्ति, तस्याः मनसि बहुविध भावनाः आगताः। यतः प्रथमं यदा अग्निमित्रः चित्रे तां दृष्ट्वा तस्याः विषये पृष्टवान्, तदा एव आरब्धा एषा भावना। एषा तु मम परिजनेषु एका अस्ति, एतस्याः विषये महाराजस्य किमर्थं कुतूहलः इति तत्पूर्वमेव तथा आसीत्। अतः सा नाम अपि न उक्तवती। अनन्तरं नाट्यस्पर्धा समयेपि स न इच्छति स्म एव मालविकायाः तथा महाराजस्य, तयोः परस्पर दर्शनं साक्षात् सा न इच्छति स्म। यतः सा तु मम परिजनेषु एका, तस्याः विषये किमर्थम् एतस्यै एतादृशी प्रीतिः इति। तत्तु सा कथमपि तत् वारयितुं न शक्ता। सा नाट्यस्पर्धा अपि जाता, गणदासः एव तत्र, गणदासः इत्युक्ते तत्र मालविका कारणेन। पुनः मध्ये मध्ये इरावती आगत्य एतयोः प्रणयव्यवहारम् उक्तवती, तदापि सा मनसि बहु दुःखम् अनुभवति स्म। तथापि महाराजस्य विषये सा कदापि तत् किमपि तथा रोषं न प्रकटितवती। अनन्तरं बन्धनं, मालविकायाः बन्धनं जातं।
बकुलावलिकया सह इरावत्याः आदेशानुसारं तस्याः बन्धनं जातम्। एवं सर्वं बहु अपराधम्, एकस्यानन्तरम् एकम् अपराधं कृतवती। यदि अहं पूर्वमेव मालविका का इति जानामि स्म तदा अन्या एव भवति स्म, कथा अन्या एव भवति स्म इति आशयः। अतः एवं वदति भगवती, त्वया अभिजनवतीं मालविकाम् अनाचक्षाणया असाम्प्रतं कृतम्। तत् श्रुत्वा परिव्राजिका वदति, शान्तं पापं शान्तं पापम्। एतत् दिस् इस् एन् एक्स्प्रेशन् used in the sense God forbid. यदा किमपि अपराधः, disapproval or disagreement with what another says, तदा एषः एतत् भवति। शान्तं पापं प्रायः एवमपि कुर्वन्ति, शान्तं पापम् इति। इत्युक्ते एतत् श्रोतुमपि न इच्छामि, एतादृशं अनर्थकर अहितकरवार्तामपि न श्रोतव्यं मया इति अर्थः। कारणेन खलु मया नैभृत्यम् अवलम्बितम्, कारणेन खलु, तत्र विशिष्टहेतुः विशिष्टकारणम् अस्ति, अत एव मया नैभृत्यम् इत्युक्ते निभृतम् इत्युक्ते मौनम् इति। तस्य इत्युक्ते विनीतभावः, कन्सील्मेंट, भिन्न भिन्न अर्थाः भवति। नैभृत्यं, निभृतस्य भावः, नैभृत्यम् अवलम्बितं, मया मौनम् अवलम्बितं, तस्याः विषये गोपनम् अथवा किमपि न कथितम्। किमिवात्र कारणं, कारणं किं, तादृशकारणं किम् इति पृच्छति धारिणी। यदि वक्तव्यं कथ्यताम्। महाराजः अत्यन्त सः यतः स्त्रीणां विषयः, तद् अत्र बहवः सन्ति, तत्र कञ्चुकी अपि अस्ति, धारिण्याः परिजनः सर्वे चेट्याः सन्ति। अतः सः पृच्छति, सः वदति, यदि वक्तव्यं कथ्यताम्, इफ् इट् इस् फिट् टु बि सेड्। बहु दाक्षिण्यपरः राजा सः, अतः तादृशम् अस्ति, सर्वैः श्रोतुं योग्यः अस्ति चेदेव उच्यताम्, कथ्यताम् इति वदति। तदा परिव्राजिका तस्याः कारणं वदति, इयं पितरि जीवति केनापि लोकयात्रागतेन सिद्धादेशेन साधुना मत्समक्षमादिष्टा संवत्सरमात्रं प्रेष्य भावम् अनुभूय ततः सदृशभर्तृगामिनी भविष्यति इति। तमवश्यं भाविनमादेशमस्याः त्वत्पादशुश्रूषया परिणमन्तम् अवेक्ष्य कालप्रतीक्षया मया तत् साधुकृतमिति पश्यामि। तस्य कारणं वदति, मन्दं मन्दम् एतस्य अर्थं वदामि। इयम् इत्युक्ते मालविका, पितरि जीवति, यदा मालविकायाः पिता जीवितः आसीत् इत्युक्ते प्रायः बहुवर्षात् पूर्वं, तस्य मरणात्, इदानीं सः नास्ति, तस्य मरणात् पूर्वं यदा सः जीवितः आसीत्, पितरि जीवति सति, सति सप्तमी प्रयोगः, पितरि जीवति केनापि लोकयात्रागतेन सिद्धादेशेन साधुना। लोकयात्रा इत्युक्ते जीवनार्थं यः भ्रमणं करोति तादृशः कोऽपि महापुरुषः। सिद्धादेशेन साधुना, कीदृशः साधुः सः? सिद्धादेशेन साधुना। सिद्धादेशः इत्युक्ते सः यद् वदति तद् निश्चयेन सत्यं भवति, तादृशः साधुः। लोकयात्रा प्रसंगेन एवमेव पर्यटन् जीवनार्थं भ्रमणं कुर्वन् सः विदर्भम् आगतवान्। तेन साधुना मत्समक्षम् इत्युक्ते सा तदा परिव्राजिका न, इदानीं कौशिकी इत्येव तस्याः भवतु, कौशिक्याः समक्षं सापि तत्र आसीत्। यदा सः आगतवान् साधुः, कौशिकी अपि तत्र उपस्थिता आसीत्। आदिष्टा, इयम् आदिष्टा, she about her it was told. किमिति? संवत्सरमात्रं प्रेष्य भावम् अनुभूय, संवत्सरमात्रम् एकवर्षपर्यन्तम् एषा
प्रेष्यभावम् अनुभूय, प्रेष्यभावम् इत्युक्ते दास्यम् अनुभूय ततः अनन्तरं सदृशभर्तृगामिनी एतस्याः सदृशः इत्युक्ते सर्वविषयेषु समानः कुले अनन्तरं रूपेण कुलेन एवं अनन्तरं किम् ऐश्वर्येण यत् वधूवरयोः ये गुणाः अपेक्षन्ते तेषां विषये अत्यन्त समर्पकं भूत्वा सदृशभर्तृगामिनी भविष्यति इति। अतः तम् अवश्यं भाविनम् आदेशम् अहं जानामि स्म। तम् अवश्यं भाविनम् आदेशम् इत्युक्ते तस्य सिद्धादेशः निश्चयेन सत्यं भवत्येव। अतः अस्याः त्वत्पादशुश्रूषया धारिणीम् उद्दिश्य वदति, त्वत्पादशुश्रूषया अहं तु मालविकां भवत्याः अन्तःपुरे दृष्टवती। पादशुश्रूषा इत्युक्ते अत्र दासीरूपेण अथवा परिजनरूपेण सा स्थिता आसीत्। परिणमन्तम् अवेक्ष्य सा मालविका अत्र परिजनेषु एका अन्यतमा भूत्वा अस्ति इति ज्ञात्वा कालप्रतीक्षया मया इतोपि समयः आसीत् एकवर्षस्य समयं पूरयितुम्। अतः केवलं समयस्य समाप्तेः प्रतीक्षया मया तत् साधु कृतम् इति पश्यामि। किमपि अपराधः न कृतः मया। अनन्तरं तस्याः आशयः प्रायः सा चिन्तयति, धारिणी तु यद्यपि मालविकायाः विषये मालविकाग्निमित्रयोः विषये किञ्चित् कठोरा आचरति, तथापि सा मृदु हृदयी इति परिव्राजिका बहुवारं, यतः सा तु तस्याः अतीव निकटवर्ती आसीत्। तस्याः परिव्राजिकायाः ज्ञानेन धारिणी अपि अतीव सन्तुष्टा आसीत्। यदा कदापि तस्याः समस्याः भवन्ति स्म, धारिणी देवी परिव्राजिकामेव पृच्छति स्म। अतः तयोः मध्ये तादृशसम्बन्धः आसीत्। सा तु धारिण्याः अन्तरङ्गम् अत्यन्त समीचीनतया जानाति स्म। सा अपि चिन्तितवती स्यात्, एकवर्षं तु दास्यं मालविकया करणीयमेव। धारिणी देवी तु अत्यन्त दयालु अस्ति, अतः अत्रैव तत् सर्वं करोतु। अनन्तरं पुनः अन्यत्र अहं वदामि, मालविका इतः अन्यत्र गच्छति। सिद्धादेशः तु सर्वथा सिद्धं भवत्येव, परिणमत्येव सत्येन। अतः किमर्थम् अन्यत्र? यद्भवति तदत्रैव भवतु इति धिया साधु कृतम् इति अहं पश्यामि। अत्र किमपि मया अपराधः न कृतः। एतद् सिद्धादेशम् अत्रैव अवलोकयन्ति अहं। संवत्सर कालप्रतीक्षया इत्युक्ते संवत्सरस्य अवसानम् अत्रैव प्रतीक्षमाणा अत्रैव तूष्णीं स्थितवती। महाराजः श्लाघनं करोति। युक्त उपेक्षा इत्युक्ते एतस्मिन् विषये एवं दृष्ट्वापि यथा न दृष्टवती तथा आचरणं युक्तमेव, अतीव योग्यमेव इति। कालिदासस्य सिद्धादेशः अनन्तरं शापप्रसङ्गः एतादृश विषयाः तस्य नाटके शाकुन्तलनाटके दुर्वासशापः भवति। विक्रमोर्वशी अपि तथैव शकुनानि सिद्धादेशः इदानीमपि इदानीन्तनजनेषु अपि एतत् सर्वं बहु अस्ति। बहवः एतत् सर्वं अतीव श्रद्धापूर्वकम् आमनन्ति। तथापि तस्मिन् कालेपि एतत् सर्वम् आसीत्। प्रविश्य इदानीं कञ्चुकी यः पूर्वम् आगतवान् आसीत्, पूर्वं कदा आगतवान्? शिल्पिदारिके
ते आनायितवान् अत्र सः तत्रैव स्थितवान् तस्य किमपि अन्यत् कार्यम् आसीत् तथापि मध्ये परिव्राजिकायाः कथा आरब्धा एवं दारिके तथा मालविका परिव्राजिकयोः प्रत्यभिज्ञानम् अभवत् अनन्तरं पुनः किं किं जातम् इति दीर्घा कथा एव जाता अतः सः एवमेव एकस्मिन् पार्श्वे तत्रैव स्थितवान् आसीत् इदानीं प्रविश्य इत्युक्ते सः कुत्रापि न गतवान् तत्रैव स्थित्वा एतत् सर्वं श्रुतवान् इदानीं सः यदा स अवसानः इति कथायाः अवसानः इति वदति अनन्तरं सः मध्ये वदति आगत्य वदति देव कथान्तरेण अन्तरितमिदम् अमात्यो विज्ञापयति विदर्भगतम् अनुष्ठेयम् अवधारितम् अस्माभिः देवस्य तावदभिमतं श्रोतुमिच्छामि इति इदानीम् एषः सन्देशः मन्त्रिणा प्रेषितः तद् एषः श्रावयति देव कथान्तरेण अन्तरितम् इदम् अमात्यो विज्ञापयति अन्तरितम् इत्युक्ते मध्ये इत्युक्ते separated or that was temporarily put aside कथान्तरेण अन्तरितम् इदम् अमात्यो विज्ञापयति यद् मया वक्तव्यम् आसीत् मध्ये अहं न उक्तवान् इदानीं मन्त्रिणः सन्देशं विज्ञापयितुम् इच्छामि इति वदति विदर्भगतम् अनुष्ठेयम् अवधारितम् अस्माभिः विदर्भगतम् अनुष्ठेयम् इत्युक्ते विदर्भ राज्यम् उद्दिश्य अस्माभिः यत् करणीयम् अवधारितम् इत्युक्ते विदर्भदेशविषये यत् अस्माभिः करणीयं विदिशा राजेन यत् करणीयं मन्त्रिः समर्थः मन्त्री इति ज्ञायते पूर्वमपि अहम् उक्तवती अतः सः किमपि स एव मन्त्रालोचनं मन्त्रिमण्डलम् इति भवति तैः सह उपविश्य किमपि सः चिन्तितवान् अस्ति तद् युक्तं वा तथा करणं योग्यं वा इति सन्देशं प्रेषितवान् अस्ति अतः विदर्भगतम् अनुष्ठेयम् अवधारितम् अस्माभिः अवधारितम् इट् हैस् बीन् considered or settled अस्माभिः देवस्य तावद् अभिमतं श्रोतुम् इच्छामि तथापि यदि यथा देवः आदिशति देवस्य अभिमतं भवतः अस्मिन् विषये भवतः कथं चिन्तयति किम् इति चिन्तयति इति श्रोतुं वयम् इत्युक्ते सर्वे सचिवाः श्रोतुम् इच्छामि श्रोतुम् इच्छामः श्रोतुम् इच्छामि इति सः वदति महाराजः मौद्गल्य इति कञ्चुकेः नाम मौद्गल्य तत्र भवतोर्भ्रात्रो यज्ञसेन माधवसेनयोः द्वैराज्यम् अवस्थापयितुं कामोऽस्मि सः अपि तस्य मनसि अपि एतदेव आसीत् यद् मन्त्री चिन्तितवान् तदेव तत्र भवतोः भ्रात्रोः यज्ञसेन माधवसेनयोः विदर्भ राजानौ विदर्भराजौ राजशब्दः रामशब्दवत् भवति यज्ञसेनः माधवसेनः उभावपि तत्र भवतोः भ्रात्रोः यज्ञसेन माधवसेनयोः द्वैराज्यम् अवस्थापयितुं कामोऽस्मि तत्र the king wishes to establish double monarchy with respect to these two cousins Yagnasena and Madhavasena. Here again this Agnimitra's decision to divide the kingdom of Vidarbha between the two claimants, that is Yagnasena and Madhavasena, on a principle of settlement to avoid mutual hostility. It's a very good thought over political move. And this decision is cordially approved by the ministers, Council of Ministers also. So they also see his farsightedness. Agre pashyamah kimarthamiti tau pruthag varadakule shishtam uttara dakshine
नक्तं दिवं विभज्योभौ शीतोष्णकिरणाविव। यदा एतादृश पद्यम् अथवा श्लोकः भवति तदा उपमा तु निश्चयेन तत्र भवति एव। पूर्वस्मिन् प्रथमपादे केवलं यद् वक्तव्यं तद् भवति, द्वितीयपादे एतदनुष्टुपतः, द्वितीयपादे तु तस्य उपमा कथमिव इति। तौ पृथग् वरदाकूले शिष्टाम् उत्तरदक्षिणे नक्तं दिवं विभज्योभौ शीतोष्णकिरणाविव। अन्वयं वदामि, एतत् पदविभागं करोमि। तौ पृथक् वरदाकूले शिष्टाम् उत्तरदक्षिणे नक्तं दिवं विभज्य उभौ शीतोष्णकिरणौ इव। वान्तादेशसन्धिः उभौ शीतोष्णकिरणौ इव। अन्वयं वदामि। शीतोष्णकिरणौ नक्तं दिवम् इव तौ उभौ उत्तरदक्षिणे वरदाकूले विभज्य पृथक् शिष्टाम्। पुनः वदामि। शीतोष्णकिरणौ नक्तं दिवम् इव तौ उभौ उत्तरदक्षिणे वरदाकूले विभज्य पृथक् शिष्टाम्। शिष्टाम् इति अत्र क्रियापदं शास् इति धातुः, तस्य लोट् लकारः, एवं करणीयम्, एतत् क्रियताम् इति। पठामि आङ्ग्ल अनुवादं। Let the two given separately the territory laying on the northern and southern banks of the Varada river as the moon and the sun rule, dividing between themselves, they should rule like the night and the day. Punah patami. Let the two govern. Govern iti shishtam iti padasya arthaha. Let the two govern separately the territory laying on the northern and southern banks of the Varda river as the moon and the sun rule, dividing between themselves the night and the day. शीतोष्ण किरणौ इव। शीतोष्ण किरणौ इव कौ स्तः यज्ञसेन माधवसेनौ। शीत उष्ण किरणौ। शीतकिरणः चन्द्रः, उष्णकिरणः सूर्यः। शीतोष्ण किरणौ नक्तं दिवम् इव। शीतकिरणः नक्तम्, उष्णकिरणः दिवम् इव इत्युक्ते चन्द्रः रात्रौ, सूर्यः दिने इव यथा तौ आकाशे विराजमानौ स्तः तथा वरदाकूले उत्तरदक्षिणे यज्ञसेन माधवसेनौ पृथक् इत्युक्ते पार्थक्येन सेपरेट्ली वरदा नाम नद्याः तीरे रक्षताम्। वरदायाः दक्षिणोत्तरयोः राज्यम् एकं तु यज्ञसेनः, अपरं माधवसेनः इति। शीतकिरणः एतत् उपमा अस्ति। शीतोष्णकिरणौ इव तौ इत्युक्ते माधवसेन यज्ञसेनौ। उत्तर वरदा विदर्भस्य नदी सा वरदा। वरदाकूले वरदायाः उत्तरदक्षिण भागे एकत्र यज्ञसेनः शासनं करोतु, दक्षिणभागे उत्तरभागे माधवसेनः राज्यं करोतु, शासनं करोतु। कञ्चुकी वदति एवम् अमात्यपरिषदे निवेदयामि। अमात्यपरिषत् इत्युक्ते कौन्सिल् आफ् मिनिस्टर्स्। एवं यद् भवता आदिष्टं तत्र निवेदयामि।
अङ्गुल्या अनुमन्यते। एवं महाराजः अस्तु एवमिति सः किमपि न वदति, एवमेव सङ्केतं करोति। निष्क्रान्तः कञ्चुकी। इदानीम् एषा प्रथमा अस्ति शिल्पीदारिका। जनान्तिकं भर्तृदारिके दिष्ट्या भर्तृदारिकोर्धराज्ये प्रतिष्ठां गमिष्यति। तस्याः अतीव आनन्दः सन्तोषः भवति। भर्तृदारिके प्रायः ताम् उद्दिश्य वदति सत्यं, यतः सम्बोधनमस्ति। भर्तृदारिके इत्युक्ते देवी मालविके, ओ राजकुमारी, दिष्ट्या भाग्यवशात् भर्तृधारकः अर्धराज्ये प्रतिष्ठां गमिष्यति। भर्तृधारकः इत्युक्ते अत्र माधवसेनः, यः मालविकायाः अग्रजः, सः इदानीम् अर्धराज्ये प्रतिष्ठां गमिष्यति। सा अभिनन्दति, यतः माधवसेनः जीवितः अस्ति इत्येव सन्तोषवार्ता मालविकायाः। इदानीं तस्य उपरि इतोपि इतः परं तस्य जीवने सन्तोषकरी वार्ता, यतः अर्धराज्यस्य स्वामी अपि जातः इति। अतः भर्तृदारिके दिष्ट्या एतत् सर्वं भाग्यवशादेव जातं खलु, अतः प्रतिष्ठां गमिष्यति। एतत् तावत् बहु मन्तव्यं यत् जीवितसंशयान् मुक्तः। सा वदति एतत् अतीव प्रथमं यत् जीवितसंशयात् मुक्तः, प्रथमं सः जीवितः अस्ति इत्येव महान् सन्तोषः जातः। एतत् तावत् बहु मन्तव्यम्, एतद् तस्य इट्स् लैक् ऐसिङ्ग् आन् द केक् तथा अस्ति, आर् फेदर् इन् द केप्, एवं यत् किमपि तथा वक्तुं शक्यते। तत् प्रविश्य कञ्चुकी विजयतां देवः। पुनः अन्या एका वार्ता आगच्छति। सः गत्वा प्रायः पुनः मन्त्रिणः सन्देशं प्रापयति। विजयतां देवः अमात्यो विज्ञापयति कल्याणी देवस्य बुद्धिः, मन्त्रिपरिषदोऽपि एतदेव दर्शनम्। पुनः यतः मन्त्री किम् उक्तवान् तद् महाराजाय निवेद्य अनन्तरमेव अग्रिमकार्यस्य एतत् पूर्वमपि तथैव खलु, सन्देशं यज्ञसेनस्य सन्देशं श्रावितवान्, अनन्तरं महाराजः किमपि आदिष्टवान् तत् पुनः मन्त्रिणे उक्तवान्, मन्त्री यदुक्तवान् पुनः आगत्य महाराजम् उक्तवान्। एतत् सर्वं नाटके, यतः एतत् सर्वं किं वयं चिन्तयामः अत्रैव एतत् सर्वं करणीयं वा इति, तथा न सभायां तत् सर्वं भवति, नाटके एवं दर्श्यते तावदेव। केवलं किं प्रमदवने एव किं सर्वं राज्यभारं सर्वं करोति वा इति न चिन्तयन्तु, अस्मिन् घट्टे एवम् अस्ति, अतः सः आगच्छति, एतद् उत्सवसमयः, अतः एवम् अस्ति। विजयतां देवः अमात्यो विज्ञापयति, अमात्यः कल्याणी देवस्य बुद्धिः इत्युक्ते भवतः एतद् यद् आदेशः अस्ति अत्यन्त सन्तोषकरः अस्ति। मन्त्रिपरिषदोऽपि एतदेव दर्शनं, मन्त्रिपरिषदः अपि एषः एव अभिप्रायः। This is the view of the ministers. द्विधा विभक्तां श्रियमुद्वहन्तौ धुरं रताश्वाविव सङ्ग्रहीतुः, तौ स्थास्यतस्ते नृपतेर्निदेशे परस्परावग्रह निर्विकारौ। द्विधा विभक्तां श्रियमुद्वहन्तौ धुरं रताश्वाविव सङ्ग्रहीतुः, तौ स्थास्यतस्ते नृपतेर्निदेशे परस्परावग्रह निर्विकारौ। उपजातिवृत्तं, यदा द्वयोः छन्दसोः मिश्रणं भवति सामान्यतः तदा उपजातिः, कदाचित् समान अक्षराणां भवति, इन्द्रवज्र उपेन्द्रवज्र एवमेव भिन्न भिन्न, तत्र एव
प्रायः 12 प्रकाराः सन्ति उपजाति छन्दसि। कदाचित् 11-12 मिश्रणम् अपि भवति। उपजाति इति वृत्तस्य नाम। द्विधा विभक्तां श्रियम् उद्वहन्तौ धुरं रथाश्वौ इव संग्रहीतुः तौ स्थास्यतः ते नृपतेः निदेशे परस्परावग्रह निर्विकारौ। तत् एकपदमेव। अन्वयं वदामि। द्विधा विभक्तां श्रियं तौ नृपतेः धुरं रथाश्वौ इव परस्परावग्रह निर्विकारौ संग्रहीतुः ते निदेशे तावदेव। पुनः वदामि। द्विधा विभक्तां श्रियम् उद्वहन्। द्विधा विभक्तां श्रियम् उद्वहन् तौ नृपतेः धुरं रथाश्वौ इव परस्परावग्रह निर्विकारौ। पुनः अत्र तौ श्रियमुद्वहन्तौ एकपदमेव, अतः तत्र एतद् मास्तु। परस्परावग्रह निर्विकारौ संग्रहीतुः ते निदेशे क्षम्यताम्। अस्तु। यत् पूर्वं यद् महाराजः उक्तवान् सूर्यचन्द्राविव इति सः उक्तवान्, तदेव किञ्चित् भिन्नतया नक्तं दिवं विभज्योभौ शीतोष्णकिरणाविव इति सः वदति। मन्त्रिणः आशयः स एव, किन्तु किञ्चित् कथं सः महाराजस्य हि अप्रिशियेट्स् द फार् सैटेड्नेस् आफ् द किङ्ग्। मन्त्री खलु, सः केवलं सूर्यस्य चन्द्रस्य विषये न वदति, इतोपि एकम् उत्तम विषयं तत्र वदति। The two kings possessing royalty divided, that means that is equally divided between them, and causing no disturbance owing to mutual restraint, will abide by your command. This is to be noted here. Yatah tau paraspara किमपि कलहम् अथवा युद्धं विना स्तः इति तावदेव पर्याप्तं न। महाराजस्य किम् उपयोगं तेन? अतः मन्त्री तदपि तस्य विषये अपि वदति। The two kings possessing royalty equally divided between them and causing no disturbance owing to mutual restraint will abide by your command as the two horses bearing the yoke of a chariot, equally divided and harmless, being mutually restrained, follow the will of the charioteer. एतदेव। यतः ते केवलं तेषां राज्ये शासनं कुरुतः इत्युक्ते एषः सार्वभौमः। Shunga dynasty was very famous and they ruled for nearly 100 years and they had so many other provincial kings under their control. So if Yagnasena and Madhavasena, if they are happy and if they are ruling the two sides, southern and northern parts of Vidarbha, in some way it should benefit the king. Atah tat katham iti mantri evam sandesh द्वारा कथयति। द्विधा विभक्तां श्रियमुद्वहन्तौ। द्विधा विभक्ताम् इत्युक्ते वरदाकुलस्य दक्षिणोत्तरपार्श्वयोः शासनं कुरुतः तौ यज्ञसेन माधवसेनौ रथाश्वाविव धुरं रथाश्वौ इव। धुरम् इत्युक्ते द योक, द बर्ड, that weight that they bear. रथाश्वौ यथा धुरं धारयन्तौ भवतः। अनन्तरं
नृपतेः निदेशे भवतः कथं सङ्ग्रहीतुः रथाश्वौ इव परस्परावग्रह निर्विकारो परस्पर सहकारः अपि अस्ति निर्विकारो परस्पर विषये ईर्ष्या क्रोधः किमपि न भवति नृपतेः निदेशे सङ्ग्रहीतुः सङ्ग्रहितृ इत्युक्ते चैरिटी तस्य रथाश्वविव यथा अश्वौ सारथेः नियन्त्रणे भवतः तथा यज्ञसेन माधवसेनौ नृपतेः निदेशे स्थास्यतः सः तेषां एषः एव तेषां स्वामी भवति परस्पर व्यवहारेण ते बाधाशून्यौ भवतः यथा रथाश्वयोः नियन्त्रणं सारथेः हस्ते भवति तयोः नियन्त्रणमपि भवतः आज्ञानुसारेण एव भवति एवमिति मन्त्री सन्देशं प्रेषयति अत्र स्थगयामः वा किमिति पश्यामः कोऽपि वक्तुम् इच्छति वा एन् जयराम इति अस्ति क्षम्यताम् आर् जयराम इति वक्तुं शक्नोति महोदय Namaskaram. Namaste. Namaste. I have one question about the language used in this. I was reading a version from 1925 book of the Malavika Agnimitram. I'm sure you're aware of that. But there, they have got all these, how do I say it? Except for the Maharaja and some of the educated people. Yes. Other people use like a vernacular Sanskrit, right? Yes, that is Prakrita. Oh, okay. That is Prakrita, I see. Prakrita. Prakrita has many types actually. Again, depending on the region, there is Latiya in Saurashtra, Magadhi, Shauraseni, different, just as each language is influenced by the regional, like borders, we speak different way, Kannada or any other language. Right. It varies from one end to other end. So it's a Prakrita. That was spoken Magadhi. That was spoken in that. How did Mahakavi, how did he introduce this? He knew all these languages? Kalidasa? Yes, definitely. Oh. If you read Rajashekara's Kavyamimamsa is I told the other day, it's a Lakshana Grantha. Lakshana Grantha is, see, the beauty in Samskrita language is, there are so many such works that have been composed just to train the poets, future poets, keeping the scale as the previous poets like Valmiki, Vyasa, Kalidasa. These are as the standard. He has composed Kavi Shiksha. How does a Kavi Sat Kavihi Kaha iti? There are so many very beautifully Kavi Samayaha Kaha. How does how can one be called as a good poet? What are the parameters? So all these, how many languages he should be knowing, and the propriety, auchityam, because as he is describing the seasons, he cannot describe something, tree that doesn't flower in Vasanta Ritu, he cannot do that. Or it can be anything, the cuckoo bird, kokilaha, kujati, he cannot do that in some other season where it doesn't happen. So what are the very basic things a poet should know? So many, it's an encyclopedia for poets. So when he writes that book, I think he has studied the style of Valmiki. Everything starts with Valmiki only. Valmiki, Vyasa, and then next is Kalidasa, Ashwagosha. All these styles they have studied, and then later keeping it as a standard, they have, for further poets, they have done it. I see. So because I've studied some Pali and lots of the Prakrits,
looks like Pali. Pali is also one. I'm not 100% sure, but I have heard Pali is also a sort of Prakrit. But mainly Pali was used to write Buddhist scriptures. Yeah. Kutra Very asti interesting. Mahodaya Bhavan? I live in London, madam. Oh, इदानीं कः समयः तत्र प्रायः मध्याह्नः वा? Yes. But the best thing is, see, Kalidasa or Samskrita, that doesn't belong to one see it and you just because you are Bharatiya, you maybe so many others may be interested in Kalidasa and Samskrita. How Kalidasa is a universal poet. Yes. That's really wonderful. I really enjoy this course, madam, very much. Because I'm teaching a very basic Sanskrit course here to some of the local friends. Mahan Santosha. You are doing such a noble service, sir. Thank you. No, but very basic Sanskrit. And I enjoy some of the tips that you gave as you're talking. I like the Sandhi, some of the little tips. I enjoy it so much. No, very, very nice to know. See, many times we feel like when people go to other places, then I think they'll get more regard for our culture, language. Yes. No, actually, you're right, because here there's a St. James school, and where many of the Western children are learning Sanskrit, madam. Very nice. Have you visited that school, sir? Yes, I'm actually helping them. There's a university here. Oh, so I have just heard about it. It's good that you spoke about it. Can you share some interesting thing about that school, sir, now? No, actually, sure, definitely. St. James School, apparently they started, I think about 25 years ago. One of the teachers from here went to India. I forget the Swamiji. He learned under the Swamiji Sanskrit. And then he came back and he started this Sanskrit program in St. James School. And it's so nice. I mean, 85% of the students there who study Sanskrit are non-Indian origin people. I have seen video clippings of those children reciting shlokas. Yes. I'm actually helping them. I'm actually helping St. James School a little bit. They have some courses in Sanskrit, so I try to improve their accent, because Western accent sometimes they don't get some of the words correctly. So. Very, very inspiring, really. Very inspiring. And one small thing. Let us call this language as Samskritam, because somewhere that happened. Yes. No, maybe even while speaking, sometimes that has become a habit, because that language has that Samyak Kritam iti artha asti khalo, ataha at least out of 10 times using it as Sanskrit, once we can tell Sanskrit, and even the children. Actually, you're right. Even our music, southern music, we call it Carnatic music, but actually it is Karnataka Sangeeta. Yes. Sangeeta, yeah. Somebody has changed and we stick to the old thing. Even we don't try to change anything. But so, nice speaking to you. One final question, madam. What is the next course that you are teaching? I do not know. Oh, you don't. I mean, have you already taught Raghuvamsam? Because Raghuvamsam has studied 1 or 2 chapters. No, to tell you frankly, this is the first Kalidasa's work that I have undertaken. I used to feel Kalidasa is not my cup of tea. I used to enjoy, not with some courage, as Kalidasa himself puts. Why can't even while talking about Raghuvamsha kings, he says about Bhagiratha who brought Ganga and all that. Even it's my one small effort, he says. When he himself talks about that, then what to say about people like us, Madrasha, who have taken this? Actually, it's a sahasa to have taken Kalidasa. But I enjoyed, sir. Really, whatever I did,
Sincerely I did. Maybe there are lapses here and there, I know, but this has given me some, I learned so many things. That is my satisfaction, not Yes. anything else. Thank you so much. Namaskar. धन्यवादाः. Namaskar. अरुण, बहु धन्यवादः महोदय. अरुण सुब्रह्मण्यम वक्तुम् इच्छति वा? अहम् अर्जुन सुब्रह्मण्यम. वदतु. अहं कुत्र अस्ति महोदय? सिंगापुर मध्ये अस्मि. I've been in Singapore since my childhood actually. Oh. I started learning Sanskritam through it's not very Samskrita Bharati, is it? I completed Kovida just this year and just great. Abhinandanani Mahodaya. संस्कृतेन एव वदतु, प्रयत्नं करोतु. आम् प्रयत्नं करोमि. वस्तुतः राता विशिष्य वृन्दाकरणं राव् सा एव मम शिक्षिका वा? शिक्षिका. अत्युत्तमं. सा मम शालादिनेषु, प्रौढशालायां सा मम छात्रा आसीत्. मम अतीव प्रिया छात्रा आसीत्. सा एव व्योम मध्ये मां योजितवती. अस्तु. व्योम. It's been such a beautiful experience learning this under you. This is the first time I'm learning Nataka actually. Until now, a few verses from Kavya here and there we've learned, and this thing, this class has been on speaker at home, and even my parents are listening. Oh, great! Namo Namah Bhagini. Namaste Bhagini. Oh, Samskrita Grihamev Bhavataha. Mahan Santoshaः. I'm doing Parichaya Bhagini. I'm going to write the exam end of August. Shubhamastu. Kovida Paryantam Karotu. Agre api यावत् जीवं पठामः वयं सर्वे. निश्चयेन. शुभमस्तु. भवत्याः ध्वनिं श्रुत्वा एव अहं पुलकिता. आत्मविश्वासः अस्ति खलु? बहु महान् सन्तोषः जातः भगिनी. नाम किं भगिनी भवत्याः? Rama Guru and husband's name. My name is Rama. रमते सर्वान्. रमा इति तत्रैव आनन्दः अस्ति खलु? You know, this Malavika Agnimitram has been sounding in the house, and my understanding of Sanskrit is very basic only, but the way you are expressing, you know, when I hear the story, I feel that I am there in the spot where everything is happening, and I am witnessing through my mind eyes. So nice the way you are explaining, Bhagini. Beautiful. No, that is one benefit if Drishya Kavya is enjoyed as Shravya Kavya, because even the other day I told, Drishya Kavya means one role, one character will be doing that Malavika, one will be Agnimitra. Whereas here, there is lot of scope for your imagination. You can bring in any character and make, you can yourself become Malavika there. Even that possibility is there. Oh, okay, true, very true. That's what happened actually. Like, I was able to picturize, you know, in this place would have been like this. She would have come like that. You know, that kind of imagination I was having. Yeah. But भवतः अर्जुनस्य गृहविषये श्रुत्वा अहं तु अतीव आनन्दिता अस्मि. See this Vyoma and Samskrita Bharati. I'm a Samskrita Bharatyaः कार्यकर्त्री. कार्यकर्त्री इत्युक्ते I don't hold any post, but I'm a volunteer from many years, and now aham Vyoma api pravishtavati. I'm really inspired, and because of that I said I'm ready to do anything for them. And the way they are doing, no, it's a wonderful job they are doing. Ataha mama yat kinchit yadaham janami tad nischayena kartum ichchami. Ataha first is
our very respectful this pranams to Vyoma and of course Samskrita Bharati, Matra Samstha. Yes, yes. And through our knowledge of Vyoma, about Vyoma, I have some family members in Chennai also who have written the Samskrita Bharati Chennai's Parichaya now. So keen they are now that they have joined Vyoma's Shiksha. So yeah, Chittur exams. No, not the Chittur exam, but The Samskrita Bharati, they are also in न प्रवेश परिचय शिक्षा कोविदा संस्कृत भारत्याः चित्तूर् परीक्षाः अपि भवन्ति व्योम संस्था द्वारा अतः no, there is, once you start learning Samskrita, there is no end to that. That is the beauty of this particular, I can't call it as language, it's a holistic learning. Yes, and yes. once you start, you will be learning as long as you live. That is what is happening with all of us. Really No stop or looking back. So for there me is also, sorry. So for me also, my first teacher for Sanskrit was Brinda Bhagini, Brinda Karan Bhagini. I think we are very blessed to have people who will inspire us to keep on going and learning more and more. I think that is न संस्कृत ये संस्कृतम् अतीव संस्कृतविषये येषाम् अथवा यासां प्रीतिः अस्ति ते निश्चयेन, if people are passionate about what they are doing, definitely they give the best, isn't it? Yes, Bhagini, I agree with you 100%. I heard you talking with Arjun and I came running. I was in the other room. I came running. Oh, they are talking. I must go there. महान् सन्तोषः. नमस्ते, धन्यवादाः अर्जुन. You are also a family member now because 2 times a week we have been hearing your voice in the house. अस्तु भगिनी, रमे मनोरमे धन्यवादाः. And so another point, actually both of us, we have learned to chant Saundarya Lahari. And I noticed that for the past few weeks, all your Jana slogans come from that and it's sung in the raga. It's so beautiful. Beautiful singing. I thought I will just make you listen different. That is why I don't chant one prayer. So I take different shlokas every day. Just whatever. God has given you a very, very divine voice, Bhagini. धन्यवादः. महान् सन्तोषः जातः. धन्यवादाः. प्रेम भात्रा महोदयः. प्रेम भात्रा कुत्र अस्ति? किञ्चित् परिचयम् उक्त्वा वदतु. Yes, Bhagini, aham Prem Batra. Aham api from London Nagaratah asmi. Okay. Kati janaah London Nagaratah kim Bharate? Aham na janami. Aham idanim just Jairam ji. Aham not know, but I know him kind of it. Not personally, but yes, from some classes. I just wanted to say, Bhagini, I am so Angrita Asmi. I have done your that third one I am doing with you, Bhagini, and Subhashita Nidhi and Madhyama Vyayoga. Hanji, Madhyama also. This is the third one I am doing with you. And as for everybody said, and so many must be saying it, thinking or not saying, I just love your voice. I wait for you to just speak. I am so love this. I wanted to read Kalidasa. I still find it very difficult. I would probably listen to all your recordings again and again. I found Madhyamika very easier than Kalidasa. Yes, that is only one act play, and moreover, it is just as Vyayoga type itself says, it is just the union of Bhima with his son Ghatotkacha. Yes. I enjoyed that one very much also, and your Subhashitani. And I would love to have another one from you. I was just looking today how many more lessons. यदा तत्र अवकाशः अस्ति, दैव प्रेरणा अस्ति, निश्चयेन यावत् जीवम् अहं तु संस्कृतकार्यं कर्तुं सिद्धा अस्मि. Yes, संस्कृतमातुः सेवा. अतः तद्विषये पश्यामः किं कर्तुं शक्यते इति. बहुशः धन्यवादः. न अद्य
अतीव किम् उत्सवः एव अद्य, यतः विदेशे स्थित्वा भवन्तः किं वदामि, भवताम् उत्साहं दृष्ट्वा मम उत्साहः द्विगुणितः भवति। धन्यवादः भगिनी, धन्यवादः। भवादृशाः अन्यान् अपि अत्र ये सन्ति ते श्रुत्वा एकः अन्य 10 जनान् यदि प्रेरयति, मम उद्देशः सार्थकः भवति। धन्यवादः भगिनी। अतः it's really very touching this thing, listening to all of you. Bahu Yes. dhanyawadaha. And Sanskrit language, whatever we say, it's not enough. It is amazing. No wonder it is called Dev language. Devi Vani Amrita Bhasha. Yeah, that's something to you. When I started learning, I haven't looked back and I just want to learn more, but I am Vriddho Asmi. Vriddha Asmi. So, when it comes to learning, I think I told that Ajaramaravat Pragnyah Vidyam Artham Cha Sadayet. Ajaramaravat, no jara, no maranam. Asmakam Samskritagyanam Vayam Vriddhaha na bhavamaha, Vayam Mrutaha api na bhavamaha. Grihita iva kesheshu Mrityuna dharmam acharet iti asti. When it comes to doing some dharma or any charity or this thing, anything like that, or any good deed, you do it as if death is at your doorstep. But when it comes to acquiring money and knowledge, do it slowly, thinking you will live long and you will not be affected by old age. Ajara maravat. Jara api nasti, maranam api nasti, tathaiva tatha chintayitva eva vayam adhyanam kurmaha. Yes, baby, yes. Sarvesham shubhamastu samskritadhyayana karyam itopi उत्साहोत्साहेन अन्यान् अपि प्रेरयन्तु। भवन्तः इदानीमेव प्रेरितवन्तः, अहमपि वदामि भवतां विषये, मम यत्र यत्र अहं गच्छामि वदामि एवम् अस्ति इति। धन्यवादाः। टेक्नालजी, धन्यवादः भगिनी, धन्यवादः। अरुण् महोदयः शाकुन्तलं पाठयति वा इति पृष्टवान् अस्ति। महोदय, यदि अवसरः अस्ति निश्चयेन तस्य योग्यता यदि देवः ददाति निश्चयेन कर्तुम् इच्छामि। अस्तु, शान्तिमन्त्रेण समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादाः सर्वेषां। शुभरात्रिः। बुधवासरे पुनः मिलामः। ये वक्तुम् इच्छन्ति अग्रिम कक्षायां निश्चयेन अवसरं कल्पयामि, अन्यथा न चिन्तयन्तु।